श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीमद् वाल्मीकि रामायणं रामायण महात्म्यं भागम् 1। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलम्। वाल्मीकिर्मुनिसिंहस्य कविता वनचारिणः शृण्वन् रामकथानादं को न याति परां गतिम्। यः पिबन् सततं राम चरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेदसमकल्मषम्। गोष्पतीकृतवाराशिं मशकीकृतराक्षसम् रामायण महामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोहवह्निं जनकात्मजायाः आदाय तेनैव तदाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमधिपाटलाननं काञ्चनाद्रिकमणीय विग्रहं पारिजातधरिमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमद राक्षसान्तकम्। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेदसादाक्षीत् साक्षात् रामायणात्मना तदुपगत समास सन्ति योगं सममधुरो बनदार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्च वदं निशामयत्वं। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुम् अरविन्ददलायदाक्षं रामं निशाचर विनाशकरं नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डभे मध्ये पुष्पकम् आसने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं वरदादिभिर्परिवृतं रामं भजे श्यामलम्। नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। जानकीकान्तस्मरणम्। जय जय राम राम। आञ्जनेय स्वामी की जय। रामायण माहात्म्यं प्रथमो अध्यायः। ஸ்ரீ ஸ்கந்த புராணத்துல உத்தரகாண்டத்துல நாரதருக்கும் சனத்குமாரருக்கும் இடையே நடந்த உரையாடல். அத்தியாயம் 1. கலியுகத்துல மக்களின் தாழ்நிலை, ராமாயணத்தை படிப்பதால் ஏற்படும் பலன்கள், ராமாயணத்தை கேட்பதற்கு உகந்த காலம், இது எல்லாவற்றையும் இந்த ராமாயண மகாத்மியமானது தெளிவாக நமக்கு உரைக்கின்றது. श्रीराम शरणः समस्त जगतां रामं विना का गति रामेण प्रतिहन्यते कलिमलं रामाय कार्यं नमः।
रामात्रस्यति कालभीमभुजगो रामस्य सर्वं वशे रामे भक्तिरकण्ठिता भवतु मे रामत्वमेवाश्रयः चित्रकूटालयं रामम् इन्दिरानन्दमन्दिरम् वन्दे च परमानन्दम् भक्तानाम् अभयप्रदम् ब्रह्म विष्णु महेशाध्या यस्यांशा लोकसाधकाः नमामि देवं चिद्रूपम् विशुद्धं परमं भजे ऋषय ऊचुः भगवन् सर्वमाख्यातं यत्पृष्टं विदुषा त्वया संसारपाशबद्धानां दुःखानि सुबहूनि च एतत् संसारपाशस्य छेदकः कथमस्मृतः कलौ वेदोक्तमार्गाश्च नश्यन्तीति त्वयोदिताः अधर्मनिरतानां च यातनाश्च प्रकीर्तिताः घोरे कलियुगे प्राप्ते वेदमार्गबहिष्कृते पाषण्डत्वं प्रसिद्धं वै सर्वैश्च परिकीर्तितं कामार्ता ह्रस्वदेहाश्च लुब्धा अन्योन्यतत्पराः कलौ सर्वे भविष्यन्ति स्वल्पायुर्बहुपुत्रकाः स्त्रियः स्वपोषणपरा वेश्याचरणतत्पराः पतिवाक्यम् अनाधृत्य सदान्यगृहतत्पराः दुःशीलेषु करिष्यन्ति पुरुषेषु शतास्पृहाम् असत्वार्ता भविष्यन्ति पुरुषेषु कुलाङ्घनाः परुषानृतभाषिण्यो देहसंस्कारवर्जिताः वाचालाश्च भविष्यन्ति कलौ प्रायेण योषितः भिक्षवश्चापि मिथ्राति स्नेहसम्भन्तयन्त्रिताः अन्नो भाति निमित्तेन शिष्यान् बध्नन्ति लोलुपाः उभाभ्यामपि पाणिभ्यां शिरः कण्डूयनं स्त्रियः कुर्वन्तयो गृहभर्तॄणाम् आज्ञां व्यत्स्यन्त्यधन्त्रिताः पाषण्डालापनिरताः पाषण्डजनसङ्गिनः यदा द्विजा भविष्यन्ति तथा वृत्तिं कदः कलिः घोरे कलियुगे ब्रह्मन् जनानां पापकर्मिणां मनःशुद्धिविहीनानां निष्कृतिश्च कथं भवेत् यथा तुष्यति देवेशो देवदेवो जगद्गुरुः ततोऽवतस्व सर्वज्ञ सूतधर्मभृताम्बर वदसूतमुनिश्रेष्ठ सर्वं एतत् अशेषतः कस्य नो जायते तुष्टिः सूतत्वज्वसनामृतात् श्रीसूत उवाच शृणुत्वं ऋषयः सर्वे यदिष्टं वो वदाम्यहम् गीतं सनत्कुमाराय नारदेन महात्मना रामायणं महाकाव्यं सर्ववेदेषु सम्मतम् सर्वपापप्रशमनं दुष्टग्रहनिवारणं दुःस्वप्ननाशनं धन्यं मुक्तिमुक्तिफलप्रदम् रामचन्द्रकथोपेतं सर्वकल्याणसिद्धितम् धर्मार्थकाममोक्षाणां हेतुभूतं महाफलम् अपूर्वं पुण्यफलदं शृणुध्वं सुसमाहिताः युक्तो वा सर्वपादकैः श्रुत्वैतदार्शं दिव्यं हि काव्यं शुद्धिम् अवाप्नुयात् रामायणेन वर्तन्ते सुतरां ये जगद्विदाः
तयैव कृतकृत्याश्च सर्वशास्त्रार्थकोविदाः धर्मार्थकाममोक्षाणां साधनं च द्विजोत्तमाः श्रोतव्यं च सदा भक्त्या रामायण परामृतम् पुरार्चितानि पापानि नाशम् आयान्ति यस्य वै रामायणे महाप्रीतिस्तस्य वै भवति ध्रुवम् रामायणे वर्तमाने पापपाशेन यन्त्रितः अनादृत्य असद्गाता सक्तबुद्धिः प्रवर्तते रामायणं नाम परं तु काव्यम् सुपुण्यदं वै शृणुदद्विजेन्द्राः यस्मिन् श्रुते जन्म जरादिनाशो भवत्यदोषः स नरोच्युतः स्यात् वरं वरेण्यं वरदं तु काव्यम् सन्तारयत्याशु च सर्वलोकम् सङ्कल्पितार्थप्रदमादिकाव्यम् श्रुत्वा च रामस्य पदं प्रयाति ब्रह्मेश विश्वाद्य शरीरभेदैः विश्वं सृजत्यत्ति च पाति यश्च तम् आदिदेवं परमं वरेण्यम् आधाय चेतस्युपयाति मुक्तिम् यो नाम जात्यादिविकल्पहीनः परावराणां परमः परः स्यात् वेदान्तवेद्यस्वरुचा प्रकाशः स वीक्ष्यते सर्वपुराणवेदैः ऊर्जे माघे सिते पक्षे चैत्रे च द्विजसत्तमाः नवाह्ना खलु श्रोतव्यम् रामायण कथामृतम् इत्येवं शृणुयात्यस्तु श्रीरामचरितं शुभम् सर्वान् कामान् अवाप्नोति परत्रामुत्र चोत्तमान् त्रिसप्तकुलसंयुक्तः सर्वपापविवर्जितः प्रयाति रामभवनं यत्र गत्वा न चोचते चैत्रे माघे कार्तिके च सिते पक्षे च वाचयेत् नवाहसु महापुण्यम् श्रोतव्यं च प्रयत्नतः रामायणम् आदिकाव्यम् स्वर्गमोक्षप्रदायकम् तस्मात् घोरे कलियुगे सर्वधर्म बहिष्कृते नवभिर्दिनैर्श्रोतव्यम् रामायण कथामृतम् रामनाम परायितु घोरे कलियुगे द्विजाः तयैव कृतकृत्याश्च न कलिर्पातते हितान् कथा रामायणस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि दुष्टानां पापनाशनम् तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद् रामायणं नरैः दुर्लभैव कथा लोके श्रीमद् रामायणोद्भवा कोटिजन्म समुत्थेन पुण्येनैव तु लभ्यते ऊर्जे माघे सिते पक्षे चैत्रे च द्विजसत्तमाः यस्य श्रवणमात्रेण सौदासोऽपि विमोचितः गौतमः शापदप्राप्तः सौदासो राक्षसीं तनुम् रामायणप्रभावेन विमुक्तिं प्राप्तवान् पुनः यस्त्वेतत् शृणुयात् भक्त्या रामभक्तिपरायणः समुच्यते महापापैः पुरुषपादकादिभिः। श्री स्कन्दपुराणे उत्तरखण्डे नारद सनत्कुमार संवादे रामायण माहात्म्ये कल्पानुकीर्तनं नाम प्रथमोऽध्यायः। जानकीकान्तस्मरणम्। जय जय राम राम। आञ्जनेय स्वामी की
जय